नमस्ते प्रिय प्रेक्षकाः। अत श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः एकविंशतितमः श्लोकः अहमत्र पठामि। यद्यदाचरति श्रेष्ठः तत्तदेवोतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। अथ श्लोकस्य पदच्छेदः। यदि यद् आचरति श्रेष्ठः तद् तद् एव इतरः जनः सः यद् प्रमाणं कुरुते लोकः तद् अनुवर्तते। अनन्तरं श्लोकस्य अस्य अन्वयः। श्रेष्ठः यद् यद् आचरति इतरः जनः तद् तद् एव आचरति सः यद् प्रमाणं कुरुते लोकः तद् अनुवर्तते। अन्ते श्लोकस्य सारांशश्च। श्रेष्ठपुरुषाः योगिविद्याः यत् प्रमाणम् आधारं च आचरन्ति सर्वे अपि लोकाः तेषां प्रमाणम् आचरन्ति। ते च यद् प्रमाणम् आधाररूपेण प्रमाणरूपेण वा अनुवर्तन्ते लोकाः तान् अनुसरन्ति च। धन्यवादः।